नमः कालकण्ठप्ररूढाय तस्मै नमः नीलकण्ठाधिरूढाय तस्मै नमः प्रोलसच्चारुचूडाय तस्मै नमो दिव्यरूपाय शान्ताय तस्मै नमस्ते नमः पार्वतीनन्दनाय सुरचित्रबर्हीकृतस्यन्दनाय नमश्चर्चिताङ्गोज्ज्वलचन्दनाय प्रविच्छोदितप्राणभृद्वन्धनाय नमस्ते नमस्ते जगत्पावनाथ स्वरूपाय तस्मै जगज्जीवनाय नमस्ते नमस्ते जगद्वन्दिताय ह्यरूपाय तस्मै जगन्मोहनाय नमस्ते नमस्ते नमः क्रौञ्चभेत्रे नमस्ते नमस्ते नमो विश्वकर्त्रे नमस्ते नमस्ते नमो विश्वगोप्त्रे नमस्ते नमस्ते नमो विश्वहन्त्रे नमस्ते नमस्ते नमो विश्वभर्त्रे नमस्ते नमस्ते नमो विश्वधात्रे नमस्ते नमस्ते नमो विश्वनेत्रे नमस्ते नमस्ते नमो विश्वशास्त्रे नमस्ते नमः शेषरूपाय तुभ्यं नमस्ते नमो दिव्यचापाय तुभ्यं नमस्ते नमः सत्प्रतापाय तुभ्यं नमस्ते नमः सत्कलापाय तुभ्यं नमस्ते नमः सत्किरीटाय तुभ्यं नमस्ते नमः स्वर्णपीठाय तुभ्यं नमस्ते नमः सल्ललाटाय तुभ्यं नमस्ते नमो दिव्यरूपाय तुभ्यं नमस्ते नमो लोकरक्षाय तुभ्यं नमस्ते नमो दीनरक्षाय तुभ्यं नमस्ते नमो दैत्यशिक्षाय तुभ्यं नमस्ते नमो द्वादशाक्षाय तुभ्यम्।